प्रधानमंत्री नरेंद्र मोदी जाति क्षेत्रवादादि विकृति समापनपरम् आह्वानं कृतवान्। जलसंरक्षणम्, आंकिकीय धनाहरणं, स्वच्छतादि सदृशाः 10 संकल्पान् स्वीकर्तुम् आह्वानम्। एकं राष्ट्रम् एकं निर्वाचनमालक्ष्य दिल्ल्याम् अद्य आयोज्यते उच्चस्तरीय समितेः द्वितीयोपवेशनं। संरचनायां कोविंद समितेः विशेषतायां ध्यानमस्ति। इस्राएल हमास संघर्षे संयुक्त राष्ट्र प्रमुखः गाजा क्षेत्रस्य जनानां सुरक्षामालक्ष्य चिन्तां प्रकटितवान्। मानवीय नियमोल्लङ्घनस्य कृतवान् चर्चा। बद्धजनानां परिजनैः सह मिलितवान् एंटोनियो गुटेरेसः। गुजरात राज्यस्य अहमदाबाद नगरे आदि महोत्सवं राष्ट्रीय जनजातीय महोत्सवम् आयोजयिष्यते। तत्र जनजातीय संस्कृतिः, शिल्पकौशलं, भोज्य पाककलाः च प्रदर्शयिष्यन्ते। एकदिवसीयायां विश्वचषक प्रतियोगितायाम् अद्य दिल्ल्याम् ऑस्ट्रेलिया नीदरलैंड दलयोः भविष्यति क्रीडा सामुख्यम्। यः क्रीडिते द्वन्द्वे दक्षिणाफ्रीका दलं बांग्लादेश दलं पराभूय अंकतालिकायां द्वितीयं स्थानम् अर्जितवत्। पैरा एशियावर्ति क्रीडासु वर्तमानं भारतस्य भद्रं प्रदर्शनम्। भारतेन अधुना यावत् 9 स्वर्णपदकानि, 12 रजतपदकानि अथ च 13 कांस्यपदकानि विजितानि। आहत्य एतानि 34 पदकानि अभवन्। अभिवादये, अहमस्मि नीतेश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः। प्रधानमंत्री नरेंद्र मोदी भारतं तथाविधं विकसितं राष्ट्रं कर्तुं सबलं प्रतिपादयति यदि हि आत्मनिर्भरेण सह सर्वेभ्यः जनेभ्यः स्वप्नान् पूरयितुं समानाधिकारान् दद्यात्। नवदिल्ल्याः द्वारकायां दशहरा पर्वणः समारोहे सभां सम्बोधयन् प्रधानमंत्री नरेंद्र मोदी जाति क्षेत्रवादादि विकृति समापनपरम् आह्वानं कृतवान्। तेन उक्तं यत् रावणदहनं तासां शक्तीनां प्रवृत्तीनां च प्रतीकभूतं भवेत्, याः जातिवाद क्षेत्रवाद नाम्नि भारतं विघटयितुं प्रयासरताः सन्ति। प्रधानमंत्री उक्तवान् यत् भारतं यथाशीघ्रं विश्वस्य तृतीया बृहत्तमा अर्थव्यवस्था भविष्यति। अथ अधुना विश्वस्य विशालतमं विश्वसनीयं लोकतन्त्रम् अस्ति। यही वो समय भी है जब भारत को पहले से बहुत सतर्क रहना जरूरी है। हमें ध्यान रखना है कि आज रावण का दहन बस एक पुतले का दहन न हो, ये दहन हो हर उस विकृति का जिसके कारण समाज का आपसी सौहार्द बिगड़ता है। ये दहन हो उन शक्तियों का जो जातिवाद और क्षेत्रवाद के नाम पर मां भारती को बांटने का प्रयास करती। ये दहन हो उन विचार का जिसमें भारत का विकास नहीं, स्वार्थ की सिद्धि निहित है। राष्ट्रपति पदासीना द्रौपदी मुर्मुः दिल्ल्याः लालकिला इति रक्तदुर्गे आयोजिते दशहरा समारोहे गतसायं सम्मिलिता अभवत्। अथ तत्र रावणदहनकार्यक्रमे अपि सहभागमकरोत्। एतस्मिन् अवसरे राष्ट्रपति पदासीना द्रौपदी मुर्मुः अकथयत् यत् दशहरा इति विजयादशमी पर्व अस्माकं राष्ट्रस्य चिन्तनं मूल्यानि च निर्दर्शयति। सा उक्तवती यत् एतत् पर्व समाजे सत्यतायाः, नैतिकतायाः, मर्यादितव्यवहारस्य च प्रेरणां राष्ट्रवासिभ्यः प्रददाति। देश के अलग अलग भागों में तथा प्रवासी भारतीयों द्वारा विश्व के कई देशों में भी पूरे उत्साह के साथ मनाया जाने वाला ये पर्व हमारे महान राष्ट्र के साझा मूल्यों और संस्कृति को दर्शाता है। बुराई पर अच्छाई और असत्य पर सत्य की जीत के रूप में विजयदशमी का ये त्योहार मानव मूल्यों एवं आदर्शों की उत्कृष्टता का प्रतीक है।
ये एक ऐसा पर्व है जो समाज में सच्चाई व नैतिकता तथा मर्यादापूर्ण व्यवहार को अपनाने की प्रेरणा देता है। एकं राष्ट्रम् एकं निर्वाचनम् इति विषये दिल्ल्याम् अद्य उच्चस्तरीयसमितेः द्वितीयम् उपवेशनं भवेत्। पूर्वराष्ट्रपतेः रामनाथ कोविन्दस्य नेतृत्वे निर्मितायाः समितेः एतदुपवेशनं महत्त्वयुतम् आकल्यते, यतः समितिः अद्य लॉ कमीशन इत्यस्य मार्गनिर्देशिकां प्रकाशयितुं शक्नोति, यत्र देशे युगपत् निर्वाचनम् आयोजयितुं विचाराः सम्मिलिताः सन्ति। इतः पूर्वं सितम्बर मासस्य 23 दिने केन्द्रप्रशासनपक्षतया निर्मितायाः एतस्याः उच्चस्तरीयसमितेः प्रथमम् उपवेशनं जातमासीत्, यत्र निर्णीतम् आसीत् यत् युगपत् निर्वाचनविषये राष्ट्रीयस्तरीयाणां क्षेत्रीयदलानां च विचाराः आमन्त्रयिष्यन्ते इति। पूर्वराष्ट्रपतेः अध्यक्षताम् एतस्यां समितौ गृहमन्त्रिणम् अमितशाहं, पूर्वसांसदं गुलाम नबी आज़ादं च समेत्य 8 सदस्याः सन्ति। विधिमन्त्री अर्जुन राम मेघवालः अत्र विशेषसदस्यत्वेन अस्ति। इस्राएल हमास संघर्षे संयुक्तराष्ट्रप्रमुखः गाजाक्षेत्रस्य जनानां सुरक्षाम् आलक्ष्य चिन्तां प्रकटितवान्। सहैव मानवीयनियमोल्लङ्घनस्य चर्चां कृतवान्। एंटोनियो गुटेरेसः तत्र बद्धजनानां परिजनैः सह अपि मिलितवान्। केन्द्रीय जनजातीय कार्यमंत्री श्री अर्जुन मुंडा अद्य गुजरात राज्यस्य अहमदाबाद नगरे आदि महोत्सवम् अर्थात् राष्ट्रीय जनजातीय महोत्सवम् उद्घाटयिष्यति। जनजातीय कार्यमन्त्रालयस्य भारतीय जनजातीय सहकारी विपणन विकास संघ समवायेन अक्टोबर मासस्य 25 दिनाङ्कात् आरभ्य नवंबर मासस्य 3 दिनाङ्कं यावत् अहमदाबादस्य वस्त्रापुरे विशालकार्यक्रमस्य आयोजनं क्रियते। अस्मिन् आयोजने शताधिकानि आपणस्थलानि भविष्यन्ति। तत्र भारतस्य जनजातीय संस्कृतिः, शिल्पकौशलं, भोज्यपाककला, आर्थिकप्रयासानां विभिन्नस्वरूपाः च प्रदर्शयिष्यन्ते। अस्मिन् अवसरे गणमान्यजनेषु संसत्सदस्या श्रीमती रामिलाबेन बारा, गुजरातस्य जनजातीय विकास मंत्री डॉक्टर कुबेरभाई डिंडोरः, अन्ये च वरिष्ठाधिकारिणः सम्मिलिताः भविष्यन्ति। भविष्य निवेश सम्मेलनस्य 7म संस्करणे भागग्रहणार्थं वाणिज्य उद्योग मंत्री पीयूष गोयलः 2 दिवसीय सऊदी अरब यात्रायाम् अस्ति। अद्य तस्य यात्रायाः अन्तिमः दिवसः अस्ति, यत्र सः उपवेशनेषु भागग्रहणं करिष्यति। प्रथमदिवसे सः सम्मेलनस्य प्रथमसत्रं सम्बोधितवान्। तेन देशे विकासाय समृद्ध्यर्थं च निवेशस्य नूतनमार्गेषु स्वविचारान् प्रस्तुतवान्। पीयूष गोयलः सकारात्मक वैश्विक प्रभावविषये बलं दत्तवान्। स्वीय यात्रावधौ पीयूष गोयलः विश्वबैङ्कस्य अध्यक्षेण अजय बंगा इत्यनेन सह मिलितवान्। पीयूष गोयलः स्वीय सामाजिकपटले तेन सह चित्राणि अपि स्थापितवान् आसीत्। न केवलं भारते अपितु विश्वे जनाः संस्कृतभाषायाः अध्ययनं कुर्वन्ति। लिथुआनिया देशस्य राजदूतपदासीना डायना मिकेविसीन् इत्येषा हिन्दीभाषया सह संस्कृताध्ययनं करोति। सांस्कृतिकभाषयोः सम्बन्धान् दृढान् कर्तुं लिथुआनिया संस्कृतविद्वान् विटिस् विदुनसः अथ च भारते लिथुआनिया देशस्य राजदूतपदासीना डायना मिकेविसीन् इत्येषा लिथुआनिया संस्कृतभाषयोः भाषापरसम्बन्धविषये एकम् अभियानं प्रचालयति। तया उक्तं यत् अस्माभिः अनयोः भाषयोः शब्दकोशः अपि प्रकाशितः अस्ति इति। Lithuanian language is officially recognized to be the closest living sister language of Sanskrit. So it is a bridge between the two peoples, and it is a very important also bridge and motive for so many of our people to reach out to research this connection and to enjoy it. Lithuanian Embassy organized a series of lectures by the Sanskrit scholar from Lithuania, Mr. Vytis Vidunas, who is also my own Sanskrit teacher from my university times, to speak about this linguistic connection, to present the most interesting examples of similarities, which are in fact striking, not just in vocabulary, which we share a lot, but also in grammatical structure. भारतीय ज्ञानपरम्परायाः सततप्रचारे निरन्तरं संलग्नस्य भारतस्य पूर्वप्रधानमन्त्रिणः श्री लाल बहादुर शास्त्रिणः प्रेरणया च
संवर्धितस्य दिल्ली स्थितस्य श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य स्थापना दिवस समारोहः विजयदशम्याः दिने अत्यन्तं हर्षोल्लासेन आचरितं गतः। अवधातव्यं यत् अखिल भारतीय संस्कृत साहित्य सम्मेलने 62-9-तमे वर्षे अक्टोबर् मासस्य 8मे विजयदशमी दिने दिल्ल्यां संस्कृत विद्यापीठस्य स्थापना कृता आसीत्। तदा काले विशेषाधिकारीरूपेण निदेशकत्वेन च डॉक्टर मंडन मिश्रः नियुक्तः आसीत्। एतस्याः संस्थायाः स्थापनायां माननीयस्य पूर्वप्रधानमन्त्रिणः महत्वपूर्णा भूमिका वर्तत। लाल बहादुर शास्त्री वर्यः एतत् विद्यापीठं विश्वपटले उपस्थापयितुं प्रायतत। क्रमशः 20-विंशतिशततमे वर्षे एप्रिल मासस्य 30 दिनाङ्के एतत् विद्यापीठं केन्द्रीय विश्वविद्यालयत्वेन संवृत्तम्। गतदिने एतस्य एव केन्द्रीय विश्वविद्यालयस्य स्थापना समारोहः कार्यक्रमः आयोजितः, यत्र मुख्यातिथिरूपेण विश्व हिंदू परिषदः अन्ताराष्ट्रीयः संरक्षकः श्रीराम जन्मभूमि समितेः च सदस्यः श्रीमान् दिनेश चन्द्रः विश्वविद्यालये उपस्थितः आसीत्। स्वीय उद्बोधने सः संस्कृत विश्वविद्यालयाय शुभकामनाः प्रयच्छन् संस्कृतस्य महत्तां प्रतिपादितवान्। कार्यक्रमस्य अध्यक्षतां तावत् विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकः अकरोत्। एकदिवसीयायां विश्वचषक प्रतियोगितायाम् अद्य दिल्ल्याम् ऑस्ट्रेलिया नीदरलैंड दलयोः क्रीडा सामुख्यं भविष्यति। एषा स्पर्धा दिल्ल्याः अरुण जेटली क्रीडाङ्गणे खेलिष्यते। वर्तमान श्रृङ्खलायाम् उभयोः दलयोः क्रीडायात्रा नास्ति सुखदा। एतस्यां स्पर्धा श्रृङ्खलायाम् ऑस्ट्रेलिया दलेन एतावता 4 स्पर्धाः क्रीडिताः, यासु क्रीडाद्वये एव विजयः अधिगतः। एकदिवसीयायां विश्वचषक प्रतियोगितायां दक्षिणाफ्रिका दलेन बांग्लादेशदलं 49+100 धावनाङ्कैः पराजितम्। एतस्यां स्पर्धाशृङ्खलायां दक्षिणाफ्रिकादलस्य एषः 4थः विजयः अस्ति। तावत् ह्यः क्रीडिते द्वन्द्वे दक्षिणाफ्रिकादलं बांग्लादेशदलं पराभूय अङ्कतालिकायां 2. स्थानम् अर्जितवत्। एतत् वार्ता संस्करणमधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।